विवाहानन्तरं यदा मातृगृहतः राधा पतिगृहम् आगतवती तदा गोविन्दः केवलं स्वीयं कार्यं करोति स्म किन्तु पत्न्याः मोहपाशेण बद्धः सः तदा तदा पत्न्याः कार्ये अपि साहाय्यं करोति स्म राधा तु तस्य कार्ये साहाय्यशम् अपि न कृतवती प्रत्युत स्वीयानि कार्याणि अपि पत्युः शिरसि एव आरोपितवती गोविंद एव अजाह गाह चारयेत गृहे जलमपि पुरयेत वस्त्राणि अपि क्षालयेत गृहमपि संमार्जयेत चुल्लीमपि ज्व ज्वालयेत् गच्छति काले एतत् सर्वं विवाहितस्य मम कर्तव्यमेव इति गोविन्दः भावितवान् एवं सत्यपि राधा पतिं भर्त्सयति स्म यदि क्षेत्रे कर्षति गोविन्दः तत्रापि गत्वा आसन्तमपि दोषं प्रदर्शस्य सा पतिं निन्दति श्रान्त्या यदि विश्रान्तिं कर् स्वीकरोति अलसः इति वदति कार्यं कर्तुम् इतस्ततः यदि सः गच्छति केवलम् अटति इति आक्षिप्त आक्षिपति यदि पत्न्या सह सम्भाषणं करोति वाचालः इति गर्हति यदि तुष्णीम तिषति किं भवान् मूकः इति पृच्छति कार्यं कृतं चेत् किमर्थं कृतं इति अकृतं चेत् किमर्थं न कृतं इति च आक्षिपति एवं पदे पदे पत्युः दोषोद्घाटनं विना तस्याः अन्यत् कार्यं किमपि न आसीत् गोविन्दः तु पत्न्याः भर्त्सनं तर्जनम् आक्षेपं च श्रुत्वापि तूष्णीमेव कार्यं करोति किमपि प्रत्युत्तरं न ददाति दातुं न इच्छति च प्रतिवेशिनः मार्गे अटन्तः जनाः च गोविन्दं दृष्ट्वा हसन्ति स्म तथापि गोविन्दः न कुप्यति हसतः तान् वदति अये मित्रवर्याः किमर्थं व्यर्थम् एव द्वात्रिंशत् दन्तान् अपि लोकाय प्रदर्शयन्ति इति एकदा राधापतिम् उक्तवती

ऊदः प्रक्षाल्य दोहनं करणीयम् इति भवत्या कदापि न उक्तम् इति गोविन्दः उक्तवान् एतत् अपि किं वक्तव्यं हन्त एतत् करणीयम् एतत् अकरणीयम् इति प्रतिदिनं सर्वं वक्तुं किं शक्यम् मूढं भवन्तं यत् अहं परिणीतवती तत् एव मम अपराधः इति राधा उक्तवती वाचा किं प्रयोजनम् मया यत् करणीयं तत् सर्वम् एकस्मिन् कागदे विलिख्य ददातु अनन्तरम् अपि यदि प्रमादः भविष्यति तदा मां भर्त्सयतु इति उक्तवान् गोविन्दः राधा एकैकं कार्यं वक्तुम् आरब्धवती गोविन्दः लेखितुं प्रवृत्तः हनुमतः पुच्छम् इव कार्याणाम् आविलः अपि वर्धितः कानिचित् दिनानि अतीतानि मकरसङ्क्रमणोत्सवः सन्निहितः गृहं सर्वं स्वच्छीकृतं गृहस्य समीपे स्थिते सरोवरे गोविन्दः वस्त्राणि प्रक्षाल्य प्रक्षाल्य निष्पीड्य च स्थापयति स्म राधा आतपे रज्जौ वस्त्राणि प्रसारयन्ती पतिं भर्सयितुम् आरब्धवती श्वः एव पर्वदिनं कार्यं तु पर्वतोपमम् अस्ति एवं शनैः शनैः यदि कार्यं क्रियते समाप्तिः कदा भवादृशः अलसः मूर्खः च प्रपञ्चे एव कोऽपि नास्ति इति एवं पतिं भर्त्सयन्ती सा निष्पीडितं वस्त्रं स्वीकर्तुं नतवती तदा तस्याः दक्षिणपादः शैवालेन आवृतायां शिलायां निहितः झटिति एव स्खलन्ती भर्सनरता सा सरोवरे पतिता జలే నిమజ్జంతి మ్రియమాణాస్మి అస్ మాం ఉద్ధరూ మాం ఉద్ధరూ ఇది సా ఉచ్చక్రోషణం కృతవీ సరోవర ఆగాధ నాస్ కఠపర్యంతం జలం అస్ భయం మాస్ శనై ఉత్తరం దా గోవిందో జలూకా రక్తం పిబతి శీఘ్రం మాం ఉద్ధరతు ఉచ్చై స్వరేణ పునః పునః ఆక్రోషణం కృతవతి